अथ श्री पृथ्वी गीता चतुर्थोऽध्यायः सृष्टिचक्रयोगः। मानव उवाच हे मातः सर्वभूतानां कालचक्रप्रवर्तिनि सृष्टे गूढं रहस्यं मे विस्तरेण निवेदय। कथं सूर्यः स्थितो लोके, कथं चन्द्रः प्रवर्तते, कथं ऋतवः प्रवर्तन्ते, कथं कालः प्रधावति, कथं जन्मः तथा वृद्धिः, कथं नाशः प्रजायते, कथं परिवर्तनं नित्यं जगत्यस्मिन् प्रवर्तते। पृथ्वी माता उवाच शृणुपुत्रे महाप्राज्ञः सृष्टिचक्रस्य निर्णयं यज्ञात्वा मानवो मोहं त्यक्त्वा तत्त्वं प्रपद्यते। सूर्योऽयं जगतः साक्षी ज्योतिषां परिरव्ययः तस्य तेजः समुत्पन्नं जीवनं भुवनत्रये। प्रकाशस्य महाशक्तिरे जीवनस्य पायणं तेजसा तेन सर्वेषां वृत्तिर्भवति नित्यदा। अहं तस्य प्रदक्षिणं कुर्वन्ति कालचौदिता। ततो वर्षस्य निर्माणं ऋतूनां च परिवर्तनं दिवारात्रिर्भवत्येव मम भ्रमणकारणात्। जागरणं विश्रान्तिश्च जीवेषु तेन कल्प्यते। वसन्तो ग्रीष्मवर्षाश्च शरद हेमन्त शिशिरः। मम यात्रानुसारं वे षड्ऋतवः प्रवर्तिताः। ऋतुभिः परिवर्तन्ते वनानि सरितस्तथा। जीवनस्य विकासोऽयं कालधर्मः सनातनः। यथा बाल्यं तथा यौवनं वार्धक्यं च शरीरिणां तथा लोकाः प्रवर्तन्ते कालस्य नियमेन वे। न किञ्चिदत्र स्थिरमस्ति नित्यं चलति सर्वथा। परिवर्तनमेवात्र सृष्टेः शाश्वते लक्षणं। बीजं भूमौ निवेशेत तदङ्कुरे उदेतिः। अंकुराद् वृक्ष संपत्तिः फले पुष्पे समन्विता। फलात् पुनर्बीज उत्पन्नं चक्रं याति पुनः पुनः। एवं सृष्टिर्नियमोऽयं दृश्यते सर्ववस्तुषु। समुद्रादुद्वेगवाष्पो मेघं रूपं प्रपद्यते। वर्षारूपेण पतति पुनः सिन्धो प्रविश्यति। जलं चक्रेण चरति न कदाचित् विनश्यति। रूपभेदं समाश्रित्य स्थितं तत्त्वं तदेव हि। एवं जीवाः शरीराणि नानारूपाणि बिभ्रति। तत्त्वतः सर्वे एकत्वं धारयन्ति सनातनं। कालः कस्यापि मित्रं न, कालः कस्यापि शत्रुता। सर्वान् समानभावेन नियमेन प्रवर्तते। यो कालस्य नियमं वे बुद्ध्या सम्यग् वेक्षते स दुःखेष्वपि न कम्पेत परिवर्तने दर्शकः। अज्ञानिनः स्थिरत्वं वे सर्वत्रैव प्रपश्यति। ज्ञानी तु परिवर्तनस्य सौन्दर्यं सवेक्षते। उदयो अस्तं गच्छति सूर्यः पुनरेवोदयं व्रजेत। एवं जीवनयात्रापि चक्रवत् परिवर्तते। पुष्पाणि विकसन्त्यादौ पश्चात् पतन्ति भूतले। न तत्र शोकः कर्तव्यः नियमो अयं प्रजापतेः। नद्यः सिन्धुः समायान्ति सिन्धुर्बाष्पं प्रपद्यते। सर्वं चक्रेण गच्छन्ति न किञ्चित् व्यर्थमेव हि। ग्रहा नक्षत्रे संघाश्च स्वमार्गेषु नियोजिताः। महतां नियमेनेव ब्रह्माण्डं धार्यते सदा। नियमानां विनाशेन न स्थितिः संभवेत् क्वचित्। ऋतं सत्यं च धर्मश्च विश्वाधारास्त्रयो मताः। अतः पुत्रे सदा पश्य नियमं प्रकृतेर्गतं। प्रकृतेः शिक्षया युक्तो जीवनं साधेद् बुधः।
सूर्यः कर्मरतः नित्यं न विश्रामं करोति हि तस्मात् कर्मपरः स्यात् त्वं लोकहितसमन्वितः चन्द्रः शीतलतां दद्यात् क्षीणो अपि पुनरेधते तस्मात् धैर्यं समाश्रित्य पुनरुत्थानमाचरेत् पर्वता धैर्यमादिश्यन्ते सागराः गम्भीरमेव च वृक्षादान गुणं पुत्र प्रकृतिः गुरुरुच्यते यः प्रकृते पाठमेतं हृदये धारयिष्यति स जीवनस्य विज्ञानं सहजेनावगच्छति ममापि कालचक्रेण यात्रां नित्यं प्रवर्तते नाहं कालस्य नियमात् कदाचित् विमुखी भवेत् युगान्तराणि बहून्येव मया दृष्टानि पुत्रक जाताः सभ्यतयः पूर्वं पुनर्नष्टाश्च कालतः न मे केवलमेकस्य युगस्यायं प्रवाहक कालः सर्वं समादत्ते सर्वं च पुनरर्पयेत् अतः मा शोकमापन्नः परिवर्तनमवेक्ष्यवे यः भवेत् नियमेनेव ततः सर्वं हितकारकम् ममापि वर्तमानोऽयं मानवलोकस्थिते क्रमः कालस्य नियतिं प्राप्तः पूर्णतां समुपागतः अतः श्रेष्ठे गुणोपेताः मानवाः सज्जतां प्रति भविष्यस्य महाद्वारं समीपे दृश्यते मया न भीतः कार्यमत्रास्ति न मोहः न च संशयः सदाचारः परो धर्मः सर्वकालेषु रक्षिता यः सत्यं सेवेते नित्यं दया च हृदि धारयेत् सकाले परिवर्तेषु सुरक्षितो भविष्यति तस्मात् जाग्रते सर्वेपि पृथिवी पुत्रा महाबलाः धर्मदीपं समालोक्य मार्गं शुद्धं समाश्रियते इति सृष्टिर्महाचक्रं श्रुत्वा मानवसत्तमः विस्मितो विनयेनाथ मातरं पुनरब्रवीत् इति श्री पृथ्वी गीतायां सृष्टिचक्रयोगो नाम चतुर्थोऽध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।